आदौ मंगलम वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। कथं सन्ति सर्वे? गृहपाठं कृतवन्तः वा? दृष्टवन्तः वा? इंदिरा महोदय भवती स्वयं, इंदिरा महोदय अनन्तरं सुकन्या महोदय, भवत्यौ तु निर्माणं कृतवत्यौ। अस्तु, तर्हि अन्ये छात्राः कृतवन्तः वा गृहपाठं? आं महोदय, पूर्वस्मिन् कक्षे वर्गे चर्चा अपि कृतवन्तः। गतसप्ताहे सम्यक् चर्चां कृतवत्या कृत्वा गृहकार्यं कृतवन्तः। एवं वा? तर्हि चर्चा जाता वा? नाम गृहपाठद्वयं वा? गृहपाठं तत्र अस्ति कर्मणि लोट् लकार अनन्तरं क्त प्रत्ययः। तर्हि अग्रे गच्छामः। अद्य अस्तु पश्यामः। अत्र अस्माकं महोदय लङ् कर्मणि न स्थापितवान्। अद्य वा श्वः अहं स्थापयिष्यामि। तेन किं भवति, एकस्मिन् एव समये अधिकाः गृहपाठाः भविष्यन्ति। इति विचार्य अहं नाम श्वः स्थापयिष्यामि भवत्याः गृहपाठम्। अस्तु, धन्यवादः। द्विकर्मकप्रयोगे किञ्चित् प्रश्नः आसीत्। तत्र गौणक्रिया कर्मस्य अनुवर्तनं भविष्यति, परिवर्तनं भविष्यति। तत्र गौणकर्मस्य प्रथमविभक्ति परिवर्तनं भविष्यति। परन्तु अत्र यदि क्रियापदं स्वीकृत्य क्रियापदस्य अनुवर्तन किम् अनुसरति, गौणपदं वा अथवा मुख्य कर्मपदं वा? तत्र गौणपदम् अनुगुणं ददातु महोदय। अत्र उदाहरणं छात्रा क्षम्यतां, अध्यापिका छात्रां प्रश्नं पृच्छति। योग्यं किल? अत्र छात्रा गौणपदं, गौणकर्म। अध्यापिकया छात्रा प्रश्नं पृष्टा भवति वा अथवा पृष्टः भवति वा? सम्यक् न अवगतम्। अत्र क्रियापदस्य उल्लेखः कृतः वा? तर्हि तत्र अध्यापिकया छात्रः प्रश्नं पृच्छते। छात्रः प्रश्नं पृष्टः। कर्मपदम् अनुगुणेन, नाम अत्र गौणपदस्य अनुगुणं क्रियापदं भवति। गौणपदं वा? तत्र परिवर्तनं भवति खलु, अतः तत्र क्रियापदमपि गौण कर्मपदम् अनुगुणं भवति। यदि छात्राः सन्ति चेत् तत्र पृच्छन्ते इति भविष्यति। अस्तु अस्तु,
तत्रापि इतोपि एकः विशेषः अस्ति। तत्र केचन धातवः सन्ति यत्र गौणपदं कर्मपदं मुख्यपदम् इति अस्ति। अनन्तरं पुनः तत्र 3 वा 5 धातवः सन्ति यत्र मुख्यकर्मपदस्य परिवर्तनं भवति, न तु गौणकर्मस्य। तद्विषये अनन्तरं उक्तवती बोधयति इति एकः धातुः अस्ति। वहति इति एकः धातुः अस्ति। अनन्तरम् अस्ति केचन धातवः सन्ति यत्र मुख्यकर्मपदस्य परिवर्तनं भवति। अस्तु महोदय। अस्तु महोदय, भवता दत्तम् उत्तरं समर्पकं नास्ति इति मन्येऽहं, परन्तु सत्यमिदं भवान् एव जानाति, सर्वं जानाति, अहं न जानामि खलु। अहं छात्रा अस्मि भोः, अहं छात्रा अस्मि, परन्तु स्टिल् महोदय क्लेशः अस्ति तत्र। अध्यापकया प्रश्नः पृच्छते, कम् ऐ मीन् लैक् छात्रम्। इदानीं भवान् उक्तवान् अध्यापकया छात्रः प्रश्नं पृच्छते। आम् इति उक्तवान् अहं। बट स्टिल महोदय देयर इज क्लेशः अस्ति खलु। आई मीन लाइक प्रश्नः अध्यापकया प्रश्नः पृच्छते इज करेक्ट इति मन्ये अहं यदा एकः एव कर्मपदम् अस्ति चेत् अध्यापकया प्रश्नः पृच्छते। यदा कर्मद्वयम् अस्ति अध्यापकया छात्रः प्रश्नं पृच्छते, तत्र प्रश्नं मुख्यकर्मपदं भवति, तेन तस्य द्वितीया एव तत्र तिष्ठति, तत्र छात्रस्य तत्र परिवर्तनं भवति, छात्र अनुगुणं कर्मपदं क्रियापदं भवति। महोदय, अस्मिन् विषये किमपि मटीरियल् नोट्स् अस्ति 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 अस्माकं संस्कृतभारत्याः एकं पुस्तकम् अस्ति, विस्तारप्रयोगः। किम् अस्ति? विस्तारप्रयोगः एव अस्ति खलु, प्रयोगविस्तारः। प्रयोगविस्तारः इति नाम्ना पुस्तकम् अस्ति। तर्हि तस्मिन् पुस्तके एतानि नाम एते सर्वे विषयाः तत्र निरूपिताः। अस्तु। प्रायशः सुकन्या महोदया अस्माकं सिग्नल् समूहे पुस्तकस्य किञ्चित् विवरणमपि स्थापितमस्ति। महोदया प्रायशः सा स्थापितवती इति अहं स्मरामि। अस्तु, पुनश्च एकवारम् अहं तत्र स्थापयिष्यामि। अस्तु महोदय, धन्यवादः। तस्मात् पूर्वम् एका सूचना अस्ति। अस्माकं प्रवेश वा परिचय परीक्षा, नाम ये शिक्षावर्गे अधुना सन्ति तेषां कृते परिचयस्य परीक्षा। ये अधुना अस्माकं परिचयवर्गः अस्ति तस्य कृते ये छात्राः प्रवेश परीक्षां स्वीकर्तुम् इच्छन्ति, प्रवेश परीक्षा अंतिम रविवासरे, जुलै मासे अंतिम रविवासरे, नाम 25तमे, एकनिमिष, 25 एव अस्ति खलु, 25तमे, 25तमे दिनाङ्के परीक्षा भविष्यति, प्रवेश परीक्षा। अखिला महोदया अद्य उपस्थिता अस्ति। सा यदा किमपि वक्तुम् इच्छति चेत् वदतु परीक्षा विषये। तावदेव महोदय, सर्वेपि सिद्धं भवतु इति एव। आमां, केचन सन्ति अस्माकं वर्गे ये प्रवेश परीक्षा दातुम् इच्छन्ति। महोदय, अन्य विषयम् एकम् अस्ति, सर्वेपि मिलित्वा एकं समयं डिसैड् करणीयं, कदा लिखन्ति इति। प्रथमं तु कति छात्राः सन्ति ये प्रवेश परीक्षा दातुम् इच्छन्ति? कार्तिक महोदय, 5 छात्राः सन्ति। 5 छात्राः, प्रायशः कार्तिक महोदय एव अत्र तेषु उपस्थितः, अन्ये तु प्रायशः अनुपस्थिताः। गणे गणे सूचना दाते प्रेषयतु अखिला महोदय। अस्तु महोदय, तेन भविष्यति।
तर्हि अस्माकं परिचय पाठ्यक्रमे एते भागाः सन्ति, नाम भाषाभ्यासः, व्यावहारिकशब्दावली, सर्वेषां समीपे पुस्तकम् अस्ति इति अहं मन्ये। तर्हि अस्मिन् वयं सन्धिकृताः, नाम सन्धिद्वयम् अधुना अवशिष्टा, सन्धि अनन्तरं काव्यकथा किञ्चित् कृता अस्माभिः, अनन्तरं सुभाषितम्, अनन्तरं भाषाभ्यास। भाषाभ्यास तु मुख्य एव। तर्हि यावत्पर्यन्तम् एतत् सर्वं कृतं, तर्हि व्यावहारिक शब्दावली अनन्तरं व्यावहारिक शब्दावली इति अस्य अभ्यासः आवश्यकः वा इति मम प्रश्नः। वा भवन्तः सर्वे गृहे एव तिष्ठन्त करिष्यन्ति? इंदिरा महोदय, सुकन्या महोदय वदन्तु। व्यावहारिक शब्दावली इति अत्र आं महोदय, स्वयमेव करिष्यन्ति। अस्तु, करिष्यामि। तर्हि अद्य सुभाषितानि वयं स्वीकुर्मः। एतत् सर्वं कृतमस्ति अस्माभिः पूर्वं। लभेत् सिकतासु इति कृतमस्ति। अनन्तरं व्याघ्रीव तिष्ठति जरा परित्यजन्ति इति। अग्रे गच्छामः। अत्र एतत् सुभाषितम् अद्य स्वीकुर्मः। स्वप्ना महोदय, भवती आरम्भं करोतु। धनानि जीवितं चैव प्रार्थे प्राज्ञ उत्सृज्येत सन्निमिते वरं त्यागो विनाशे नियते सति। अधुना सर्वप्रथम किं करणीयमस्ति? पदच्छेद करणीयमस्ति। धनानि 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 इत्युक्ते धनानि, क्षम्यतां, धनानि, अस्तु। अधुना पदच्छेद करोतु। धनानि जीवितं च एव अनन्तरं परार्थे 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 इत्युक्ते पर अर्थे, अन्येषां कृते पर अर्थे परार्थे प्राज्ञ उत्सृजेत्। प्राज्ञ उत्सृजेत्। सन्निमित्ते वरं त्यागो विनाशे नियते सति इति सुभाषितम् अस्ति। अत्र प्रथमं क्रियापदं किम् अस्ति स्वप्ना महोदय? क्रियापदं किम् अस्ति अत्र? उत्सृजेत्। उत्सृजेत् इति क्रियापदम् अस्ति। कर्ता कः अस्ति अत्र? धनानि। पश्यतु अत्र प्राज्ञः इत्युक्ते किम्? प्राज्ञः इत्युक्ते बुद्धिमानः। ज्ञः इत्युक्ते ज्ञानं, यः यस्य समीपे ज्ञानम् अस्ति, प्राज्ञः। प्राज्ञः। तर्हि अत्र प्राज्ञः वयं वक्तुं शक्नुमः वा इति कर्मपदमस्ति, कर्तापदमस्ति। प्राज्ञः प्राज्ञः उत्सृजेत्। प्राज्ञः उत्सृजेत्। प्राज्ञः किम् उत्सृजेत्? प्राज्ञः उत्सृजेत्। प्राज्ञः धनानि उत्सृजेत्। धनं धने धनानि, धनानि उत्सृजेत्। प्राज्ञः धनानि कदा उत्सृजेत्? कदा उत्सृजेत्?
यदा ते जीवितं सन्ति तदा एव ते उत्सृजेत। उत्सृजेत इत्युक्ते दानरूपेण ददाति, व्ययं करोति। प्राज्ञः धनानि उत्सृजेत। प्राज्ञः कदा धनानि उत्सृजेत? प्राज्ञः जीवितं च एव धनानि उत्सृजेत। प्राज्ञः धनानि जीवितं एव, जीवितं च एव। महोदय, अहं चिन्तयामि धनं एंड जीवनं प्राज्ञः परार्थे उत्सृजेत द्वयमपि। जीवनम् उत्सृजेत। हाँ, अत्र जीवितं च एव परार्थे उत्सृजेत। नाम यदा ते जीवित धनं तनु द्वयमपि परार्थे प्राज्ञः उत्सृजति इति तथापि अस्ति, अत्र च अस्ति, अतः जीवितं जीवनमपि ते परार्थे अस्तु, तथापि वक्तुं शक्नुमः। आम्, प्राज्ञः धनानि जीवितं नाम स्वजीवनम् इति वक्तुं शक्नुमः। जीवितं च परार्थे उत्सृजेत। परार्थे उत्सृजेत। उत्सृजेत इत्युक्ते ददाति, दानं करोति, व्ययं करोति। परार्थे त्यजति। सन्निमित्ते, सपना महोदय, अत्र सन्निमित्ते, अत्र शब्दद्वयमस्ति, सन्निमित्ते। सन्निमित्ते वरम त्यागो। त्यागः विनाशे नियते सति। सन्निमित्ते वरम त्यागः। सन्निमित्ते इत्युक्ते सन् इत्युक्ते अधुना प्रचलति, समये एव। सन्निमित्ते वरम त्यागः विनाशे नियते सति। नाम तस्य विनाशः तु भविष्यति एव। कस्य विनाशः भविष्यति? धनस्य विनाशः भविष्यति, जीवस्य विनाशं भविष्यति। अतः तस्मात् विनाशात् पूर्वम् एव तस्य अन्येषां कृते यदा उत्सृजेत तदा एव तस्य वरं भवति, तदा एव वरं भवति। त्यागः एव वरं भवति। महोदय, सत्निमित्ते इति अहं अत्र सत्निमित्ते अस्ति। गुड रीजन। सत्निमित्ते फॉर गुड रीजन। सत्निमित्ते वरं त्यागो। क्षम्यतां, सत्निमित्ते अस्ति, तस्य सन्धिकार्यं कृत्वा सन्निमित्ते इति भविष्यति। सत्निमित्ते वरं त्यागः विनाशे नियते सति। गीता महोदय, भवती एव वदतु। धनम् अपि धनस्य अपि जीवनस्य विनाशं नियतः अस्ति इति। I mean like नाशः भवति। अतः प्राज्ञः परार्थाय परार्थे I mean for good reason, for the sake of others, if there is a good reason of others, for that प्राज्ञः द्वयमपि त्यजति। तथा नास्ति। नाम सन्निमित्ते वरं त्यागो विनाशे नियते सति। विनाशे नियते सति इत्युक्ते नाम तस्य विनाशः निश्चितम् अस्ति। विनाशः भविष्यति एव। कस्य विनाशः भविष्यति एव? धनस्य विनाशः, जीवनस्य विनाशः। जीवनस्य इत्युक्ते नाम मृत्यु तो अटलः अस्ति, नाम भविष्यति एव। यदा तदा भवति, नाम तदा विनाशः नियते सति, विनाशः निश्चितम् अस्ति,
तदा किं वरमस्ति? त्यागः सन्निमित्ते। त्यागः तदर्थमेव प्राज्ञः त्यागं करोति। धनस्य जीवनस्य त्यागं श्रेष्ठः अस्ति। तदर्थमेव प्राज्ञः परार्थे त्यागं धनस्य जीवनस्य च त्यागं करोति, उत्सृजति। सत् निमित्ते सत्कार्यार्थं त्यागः एव वरमस्ति। केन कारणेन वरमस्ति? विनाशः नियते सति, नाम तस्य विनाशः भविष्यति एव, विनाशः निश्चितः अस्ति। अतः सन्निमित्ते वरं त्यागो। अतः धनस्य जीवनस्य योग्य समये त्यागः एव वरमस्ति इति सुभाषितकारः वदति। प्राज्ञः उत्सृजेत्। अतः प्राज्ञः उत्सृजति। सरस्वती महोदय, सुभाषित कुत्र अस्ति? परिचय पुस्तके अस्ति अस्माकम् 141तमे पृष्ठे अस्ति। सरस्वती महोदय, भवती अस्य किञ्चित् विवरणं ददाति वा स्वशब्देन? अस्ति वा सरस्वती महोदय कक्षायाम्? आम् महोदय। वदतु। अवगतं न भवति। क्षम्यतां, पुनः एकवारं वदतु, किञ्चित् उच्चैः वदतु। I couldn't understand. Can you hear me? Yeah, now I can hear. You could not understand. Okay. Yeah. Not able to find it, महोदय। कुत्र अस्ति? सरस्वती महोदय। धनानि जीवितं च एव परार्थे प्राज्ञ उत्सृजेत् सत् निमित्ते वरं त्यागः विनाशे नियते सति। So धनानि जीवितं, okay, प्राज्ञः इत्युक्ते अवगच्छति वा? प्राज्ञः इत्युक्ते किम्? learned or बुद्धिमान वा विद्वान? wise person. Yeah. प्राज्ञः उत्सृजेत्। प्राज्ञः उत्सृजेत्। प्राज्ञः धनानि उत्सृजेत्। प्राज्ञः धनानि उत्सृजेत्। प्राज्ञः धनानि उत्सृजेत्। अन्यत् किम् उत्सृजेत्? प्राज्ञः धनानि जीवितं च उत्सृजेत्। किमर्थं? परार्थे उत्सृजेत्। च एव परार्थे उत्सृजेत्। यावत्पर्यन्तं स्पष्टमस्ति वा? प्राज्ञः धनानि जीवितं च एव परार्थे उत्सृजेत्। The बुद्धिमान धनानि जीवितं, both life and all wealth he will give up for the sake of others. अत्र द्वितीयां पंक्तौ किमस्ति लिखितं? सन्निमित्ते वरं त्यागो विनाशे नियते सति। सत् निमित्ते वरं त्यागः विनाशे नियति सति। सत् निमित्ते इत्युक्ते सत्कार्यार्थे। सन्निमित्ते सत्कार्यार्थे किं करोति? त्यागः। कस्य त्यागः? धनस्य त्यागः, जीवनस्य त्यागः। सत्कार्यार्थे त्यागः एव वरम् अस्ति। सत्कार्यार्थे त्यागः एव वरम् अस्ति। किमर्थं? विनाशे नियते सति, नाम तस्य धनस्य अनन्तरं जीवनस्य नाशं भविष्यति एव, तस्य नाशं निश्चितम् अस्ति। अतः सत् निमित्ते सत्कार्यार्थे त्यागः एव वरम् अस्ति इति प्राज्ञः जानाति। वरम् इत्युक्ते किं महोदय? वरम् इत्युक्ते
boon, right? तस्य अपेक्षा श्रेष्ठं श्रेष्ठ वरम इत्युक्ते श्रेष्ठः तस्य अपेक्षया त्यागः एव श्रेष्ठः. So the first sentence says the wise or the learned they give up their wealth and life for the sake of others. That tyagam, right? For good reasons, for satkarye, for good work or good deeds. The tyagam that they do for good deeds is beneficial for removing the vinasham. What is it? Yeah, so for good deeds, tyagah eva is the best option because in any case, both of them are going to get destroyed. Yeah. So at the right time. What both jivitam and dhanani? Jivanam and dhanani, because both of them are going to get destroyed or nasha bhavishyati. Etena karanena tasya tayoho tyagah eva varam asti dhanasya anantaram jivanasya. So in this case, varam is the best option, right? Kinda. Varam tyagah varam. वरम इत्युक्ते किंचित श्रेष्ठम नाम तत्र यदा विकल्पः अस्ति चेत् वरम अस्ति त्यागः एव वरम अस्ति इति अर्थः. राजश्री महोदय स्पष्टमस्ति वा? जया महोदय? आं महोदय. जया महोदय भवत्याः विनाशे नियते money and life for others is nashtam, right? हाँ, तस्य त्यागः श्रेष्ठ वरम अस्ति इति उक्तवान्. हाँ, अनिल महोदय भवान्. विनाशे अनिल महोदय न श्रूयते. विनाशे नियते सति सप्तमी एव अस्ति. सप्तमी अस्ति. विनाशे नियते सति. विनाशे नियते सति. सति सप्तमी अस्ति. सति सप्तमी नाम विनाशे नियते सति नाम विनाशे नियते सति तदा सन्निमित्ते वरम त्यागः. सति सप्तमी कः प्रयोजनः अस्ति? प्रश्नं पृष्ठे सति शिक्षकः उत्तरं ददाति. नाम यदा भवान् प्रश्नं पृच्छति तदा एव शिक्षकः उत्तरं ददाति. प्रश्नं पृष्ठे सति शिक्षकः उत्तरं ददाति. नाम क्रिया तत्र द्वयम् एकस्मिन् एव समये यथा एकः घटना भवति तदा एव अन्या घटना भवति, अन्यां घटनां भवति. तर्हि तत्र ध्वनिः सम्यक् न आयाति भगिनी. अनिल महोदय, अत्र विनाशे नियते सति नाम तस्य विनाशः अधुना प्रचलन् अस्ति खलु. धनस्य विनाशः, जीवनस्य विनाशः तु अधुना सा प्रक्रिया अधुना अपि प्रचलन् अस्ति. सा प्रक्रिया अधुना अपि प्रचलन्ती अस्ति खलु. आम् महोदय. अतः तत्र सति सप्तमी. विनाशे नियते सति. महोदय, धनं जलम् एतादृशपदं सदा अहम् एकवचने एव दृष्टवती. अत्र तेन तत्र बहुवचनस्य प्रयोगः कृतः. जलम् अपि जलानि इति भवति वा? जलानि इति तु कुत्रापि न दृष्टः. न भवति. जलानि अनन्तरं मधु. मधु इत्युक्ते हनी उच्यते खलु. तस्य अपि बहुवचने नास्ति. दधि. दधि इत्युक्ते अस्माकं किं वदामि कर्ड इति अस्ति खलु. तस्य अपि एकवचने एव प्रयोगः भवति. दधिनी इति न भवति. कलेक्टिव नाउन इति चिन्तयामि. कलेक्टिव नाउन. आङ्ग्लभाषायां कलेक्टिव नाउन इति वदामः. ग्रुप. परञ्च अत्र तस्य प्रयोगः कृतः सुभाषितकारेण.
धनानि इति उक्तः। अस्तु, अत्र एका प्रहेलिका इति अस्ति, प्रहेलिका नास्ति, किमस्ति अत्र समस्या अस्ति। कः वदति? इंदिरा महोदय, सरस्वती महोदय भवती वदतु। तातेन कथितम्। सरस्वती महोदय अस्ति वा? सारी म्यूट मत। हाँ, वदतु। तातेन कथितं पुत्र लेखं लिख ममाज्ञया त न तेन लिखितो लेखः पितुराज्ञा न लोपिता। तातेन तत् तातेन इत्युक्ते पिता, तातः इत्युक्ते पिता। तातेन कथितं, तातेन किं कथितं? तातेन कथितं कस्मिन् प्रयोगे अस्ति सरस्वती महोदय? तृतीया विभक्ति तातेन। तातेन कथितं, पित्रा कथितं, मया उक्तं, मया कथितं कस्मिन् प्रयोगे अस्ति? कर्मणि। कर्मणि प्रयोगे अस्ति। तातेन तृतीया, तातेन तृतीया विभक्ति। तातेन कथितं, तातेन किं कथितं? पुत्रः। पुत्र लेखं लिख, लेखं मीन्स लेटर, लेखं लिख मम आज्ञया, मम आज्ञया। आज्ञया। As per my request or as per my order, write a letter. मम आज्ञया लेखं लिख, लेखं लिख। न तेन लिखितो लेखः पितुराज्ञा न लोपिता। हाँ, तातेन कथितं पुत्र लेखं लिख मम आज्ञया, न तेन लिखितो लेखः पितुराज्ञा न लोपिता। हाँ, सरस्वती महोदय करोतु। तातेन किं कथितं? पुत्र लेखं लिख इति मम आज्ञा अस्ति इति लिख। तेन किं कृतं? तेन किं कृतं? तेन लिखितः, तेन लेखः न लिखितः, तेन लेखः न लिखितः। केन लेखः न लिखितः? पिता तातेन। इंदिरा महोदय, केन लेखः न लिखितः? पुत्रः। पुत्रेण लेखः न लिखितः। अनन्तरम् अग्रे किं वदति? पितुः आज्ञा, पितुः आज्ञा न लोपिता। पितुः आज्ञा न लोपिता। समस्या क्या अस्ति? तेन लेखः अपि न लिखितः, तेन लेखः न लिखितः, अपितु पितु आज्ञाः अपि न लोपिता। पुत्रेण लेखः न लिखितः, पितु आज्ञा अपि न लोपिता। लोपिता इत्युक्ते तस्य भङ्गः कृतः, नाम पितु आज्ञा अपि पालिता, परञ्च लेखः अपि न लिखितः इति वदति। तर्हि अत्र कथं सम्भवमस्ति? पितुः आज्ञा अस्ति लेखः लिख, परञ्च पुत्रेण लेखः न लिखितः, पितु आज्ञा अपि न लोपिता। अत्र समस्या कुत्र अस्ति? लोपिता न लोपिता इत्युक्ते पालयित्वा, पालिता इति वक्तुं शक्यते। लोपिता अर्थे द्विअर्थं भविष्यति वा?
लोपिता लोपिता इत्युक्ते तेन तस्य पालनं कृतं, न लोपिता इत्युक्ते न अपाकृता इति वक्तुं शक्यते। He did not disregard his wish. परन्तु कोऽपि अन्य अर्थः अपि भविष्यति वा? न, तत्र अन्य अर्थः तु नास्ति, लोपिता इत्युक्ते लोपिता एव अस्ति। अनन्तरं समस्या कुत्र अस्ति? अखिला महोदय, न तेन लेखः लिखितः, पितु आज्ञा अपि न लोपिता। उत्तरं न जानामि महोदय। न जानाति, परञ्च प्रयत्नं करोतु। I have to explain the shloka. अत्र नाम किं वक्तुम् इच्छति? अत्र तेन लेखः अपि न लिखितः, पितृआज्ञा, तेन लेखः न लिखितः, पितृआज्ञा अपि न लोपिता। कथम् इति सम्भवति? न जानामि। न जानाति। अस्तु, इन्दिरा महोदया। महोदय, पुत्रेण लेखं पुत्रेण लेखः लिखितः, पितुः आज्ञायाः अपि उल्लङ्घनं न कृतवान्। तत्र किमपि अस्ति? कथम् एतत् सम्भवम् अस्ति? कथम् शक्यमस्ति? तेन लेखः अपि न लिखितः, पितु आज्ञा अपि न लोपिता। तेन लिखितः लेखः न पितुराज्ञा न लोपिता। एतत् भवति वा? एतत् तु न भवति। पश्यतु, अत्र उत्तरम् अत्र अस्ति। न तेन लिखितो लेखः, न तेन लिखितो लेखः, न तेन इत्युक्ते न तेन, नमः नमः नमःस्य न तेन, तृतीया विभक्ति। न तेन लिखितः लेखः, अत्र अस्ति उत्तरम्। न तेन लिखितः लेखः, न तेन लिखितः लेखः, पितुः नाम नमस्कृत्य लेखः लिखितः, नाम नत्वा लेखः लिखितः, लेखं लिखितः, पितुः आज्ञा न लोपिता। अत्र समाधानम् अस्ति अस्य। अवगच्छन्ति वा सर्वे? एकवारं वदतु महोदय। न तेन लिखितः लेखः, अत्र किम् अस्ति? शब्दद्वयमस्ति चेत् तस्य अभिप्रायः, तस्य अर्थः किं भवति? न तेन लिखितः लेखः, तेन लेखः न लिखितः। परञ्च यदा अत्र एक एव शब्दः अस्ति, न तेन, नतने इत्युक्ते, क्षम्यताम्, नत्वा लेखं लिखितः। नमः, नमः अस्ति इत्युक्ते नत्वा, क्षम्यताम्, नत्वा, नत्वा। प्रत्ययः तत्र नतः, न तेन लिखितः लेखः, न तेन, हाँ, न तेन लिखितः लेखः। राजश्री महोदय। हाँ, यदा अत्र शब्द नाम एक एव शब्द अस्ति न तेन, तर्हि तस्य अर्थः किं भवति? हाँ, पुत्रः पितरं नमस्कृत्य लेखः लिखितः, न तेन लिखितः लेखः, पितुः आज्ञा न लोपिता। यदा अत्र तस्य विभाजनं पृथक् कुर्मः चेत् किम् अर्थं भवति? न तेन लिखितः लेखः, तेन लेखः न लिखितः इति तस्य अभिप्रायः भवति। परञ्च वस्तुतः समस्या कुत्र अस्ति? अत्र एक एव शब्दः भवेत्, न तेन लिखितः लेखः इति अस्ति। अग्रे कस्य अस्ति क्रमः? इन्दिरा महोदय भवती स्वीकरोतु। श्लोकार्धेन प्रवक्ष्यामि। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः, परोपकारः पुण्याय पापाय परपीडनम्। किं वदति अत्र? श्लोकार्धेन प्रवक्ष्यामि यत् उक्तं ग्रन्थकोटिभिः, परोपकारः पुण्याय पापाय परपीडनम्। अत्र
क्रियापदं किमस्ति अस्मिन् श्लोके वा सुभाषिते? प्रथम पंक्त्यां ग्रन्थकोटिभिः तृतीय विभक्ति बहुवचनं कर्तरिप्रयोगः नास्ति। प्रवक्ष्यामि प्रवक्ष्यामि इति क्रियापदम् अस्ति। प्रवक्ष्यामि इति क्रियापदमस्ति। प्रवक्ष्यामि कः प्रवक्ष्यामि? अहं प्रवक्ष्यामि। उत्तमं। तर्हि कर्ता कः अस्ति? अहं। प्रवक्ष्यामि इति क्रियापदम् अस्ति। प्रवक्ष्यामि इत्युक्ते किं? वदामि, अहं वदामि। अहं किं वदामि? अहम् इत्युक्ते कोऽपि विद्वांसः अस्ति, कोऽपि विद्वान् अस्ति, क्षम्यतां, कोऽपि विद्वान् अस्ति, सः वदति, सः वदति अहं प्रवक्ष्यामि। अत्र लिखामि अहं प्रवक्ष्यामि। अहं प्रवक्ष्यामि। अहं किं अहं प्रवक्ष्यामि, अहं वदामि। यदुक्तं प्रवक्ष्यामि। अहं प्रवक्ष्यामि। कथं प्रवक्ष्यामि? श्लोकार्धेन, अर्धश्लोकेन एव वक्ष्यामि। श्लोकः अर्धेन, अर्धश्लोकेन एव वक्ष्यामि। अर्धश्लोकेन एव वक्ष्यामि। अर्धश्लोकेन किं वक्ष्यामि? नाम यद् उक्तं ग्रन्थ कोटिभिः, कोटिग्रन्थाः सन्ति, कोटिग्रन्थभिः, ग्रन्थकोटिभिः यद् उक्तं, नाम यदा नैकानां ग्रन्थानां संग्रहः अस्ति, कोटिशः ग्रन्थाः सन्ति, तेषु यद् उक्तम् अस्ति अहम् अर्धश्लोकेन एव वक्ष्यामि। अहम् अर्धश्लोकेन एव वक्ष्यामि। अवगच्छन्ति वा सर्वे तस्य अर्थः? आं महोदय। किं वदामि अर्धश्लोकेन? परोपकारः पुण्याय भवति, परपीडनं पापाय भवति इति अहं वदामि। इति वदति। परोपकारः पुण्याय, पापाय परपीडनं। पापाय परपीडनं। तर्हि तस्य अर्थः किमस्ति? परोपकारः पुण्याय, परोपकारः पुण्याय, पापाय परपीडनम्। इन्दिरा महोदय। परोपकारः पुण्यं जनयति, पापकार्यं परपीडनं पापं जनयति। नाम पुण्यस्य कृते परोपकारः, पुण्यस्य कृते परोपकार, पुण्याय, पुण्यस्य कृते, पुण्यस्य कृते परोपकारः करोतु। यदा परपीडनं करोति चेत् पापम् अर्जयति। पापं नाम तस्य अर्जनं भवति। तस्य अर्जनं पापस्य वा पुण्यस्य? सरलमेव अस्ति। अत्र कुत्रापि क्लेशः अस्ति वा? जया महोदय, राजश्री महोदय, अखिल महोदय अवगच्छति वा? परोपकारः। स्वप्ना महोदय भवती वो। So what is the connection between the first and the second line? I didn't understand. So he is saying that there are lakhs and koti granthas are there. So all those granthas, whatever they are telling you, I will tell you in just half a shlok. And what is that? What I will tell you in half a shlok is paropkarah punyaya papaya parapidanam. That's it. अत्र आङ्ग्लभाषायां वदामि चेत् सम्यक् झटिति सर्वे अवगच्छन्ति। यदा संस्कृतेन एव तस्य विवरणं दास्यामि चेत् किञ्चित् क्लेशाय भवति। लक्ष्मी महोदय, सत्यं वा न वा? महोदय, एकवारम् आङ्ग्लभाषायां वदतु, पुनः आङ्ग्लभाषया वदामि चेत् सर्वे झटिति अवगच्छन्ति। ओ इति अस्ति वा? Then say same thing in Sanskrit, so that we will learn both fast. आङ्ग्लभाषाया अर्थं
पूर्णं न वक्तुम् आवश्यकम् अर्ध हाफ इफ यू टेल हाफ तदेव अवगच्छति संस्कृते वदिष्यति चेत् तत्समये अवगच्छामः किन्तु सम्यक् अवगतं वा इति निश्चयम् आङ्ग्लभाषायां यदा वदति तदा एवं तथा अस्ति वा अस्तु अग्रे गच्छामः कस्य क्रमः अस्ति अधुना अग्रे अनिल महोदय अस्ति वा महोदय I will skip today. You will skip. अस्तु अस्तु चिन्ता नास्ति कार्तिक महोदय भवान् स्वीकरोतु आं महोदय एतत् स्वीकरोतु जलबिन्दुनिपातेन क्रमशः पूर्यते घटः हेतु सर्वविद्यानां धर्मस्य च धनस्य च अत्र प्रथमं जलबिन्दुनिपातेन क्रमशः पूर्यते घटः कर्मशः पूर्यते घट अत्र क्रियापदं किमस्ति प्रथमं क्रियापदं पूर्यते घटः पूर्यते कदा पूर्यते एकनिमिष पूर्यते कस्मिन् प्रयोगे अस्ति पूर्यते पूर्यते कर्मणि प्रयोगः भविष्यति कर्मणि प्रयोगे अस्ति चेत् कर्ता कस्मिन् कस्यां विभक्तौ भवति तृतीया विभक्तौ अत्र तृतीया विभक्तौ कः शब्दः अस्ति जलबिन्दुनिपातेन जलबिन्दुनिपातेन पूर्यते जलबिन्दुनिपातेन पूर्यते जलबिन्दुनिपातेन कः पूर्यते घटः पूर्यते घटः क्रमशः पूर्यते अधुना जलबिन्दुनिपातेन तस्य विवरणं किमस्ति जलबिन्दुः इत्युक्ते जलस्य बिन्दु वाटर ड्रॉप जलबिन्दु निपातेन इत्युक्ते घटे पतति जलबिन्दु निपातेन घटः क्रमशः पूर्यते अग्रे किं वदति सुभाषितकारः हेतुः सर्वविद्यानां धर्मस्य च धनस्य च सः हेतुः सर्वविद्यानां धर्मस्य च धनस्य च सर्वविद्यानां धर्मस्य पूरयते च धनस्य अपि पूरयते विद्या धर्मम् अपि ददाति धनम् अपि ददाति बिन्दुबिन्दुवत् अत्र विद्या धर्मस्य सम्बद्धः नास्ति विद्यायाः सम्बन्धः केन सह अस्ति जलबिन्दु सा क्रिया अस्ति खलु जलबिन्दुनिपातेन घटः पूर्यते तथैव तथा एव यदा सर्वविद्यानां निपतति अर्जयन्ति जनाः अर्जयन्ति धर्मः च धर्मं च धनम् अपि आगच्छन्ति अधुना अत्र पश्यतु जलबिन्दुनिपातेन घटः पूर्यते अत्र एक एव शब्दः अस्ति जलबिन्दुनिपातेन नाम कि घटः पूर्यते जलबिन्दुनिपातेन एकस्मिन् समये एक एव जलबिन्दु तत्र निपतति जलबिन्दुः निपतति एकस्मिन् समये एक जलबिन्दु एव निपतति नाम क्रमशः जलबिन्दुनिपातेन घटः पूर्यते नाम घटस्य पूर्णत्वं भवति अवगच्छति वा तद्वत् सः हेतु एव कस्य अस्ति सर्वविद्यानां सः हेतु एव नाम सर्वविद्या वयं सर्वे कथम् अर्जयामः निपातेन एक क्रमशः अद्य कर्मणि प्रयोगस्य तत्र पुनः अभ्यासः अग्रे कर्तरि प्रयोगस्य अद्यक्त क्रमशः वयं ज्ञानम् अर्जयामः इति तस्य अर्थः तथैव धर्मस्य अपि तथैव अस्ति सः हेतु धर्मस्य अपि
लघु लघु कार्याणि करोतु, अस्माकं धर्म नाम धर्मम् आश्रित्य कार्यं करोतु, लघु लघु कार्यं करोतु चेत् धर्मः नाम वयं तस्य धर्मस्य घटः पूर्णं भवति इति तस्य अर्थमस्ति। तथैव धनस्य अपि सः हेतु धनस्य अपि अस्ति। नाम किञ्चित् धनम् अस्ति, तत् धनम् अर्जयतु, नाम धनस्य सञ्चयनं करोतु, लघु लघु नाम यदा नाम किं वदामः, कथं वदामः, किञ्चित् धनम् अस्ति चेदपि तस्य यदा सञ्चयनं भवति चेत् अनन्तरं घटं पूर्णं भवति, धनस्य घटं पूर्णं भवति। महोदय, हेतु इत्युक्ते कारणं न, सः हेतुः, सः लक्ष्यं, सः लक्ष्यं, कारणं न, कास् न अस्ति वा? हेतुः कारणं नास्ति। लक्ष्मी भगिनी, कारणं इत्युक्ते रीजन, I mean like in regional language as in Kannada, karana is hetu is same bhagini. In Sanskritam karana is different bhagini. Karana ityukte in Kannada hetu, it means same. अत्र नियम इति स्वीकरोतु, अत्र हेतुः सः नियमः, अत्र धर्मस्य विषये अपि सः नियमः, धनस्य विषये अपि सः नियमः, विद्यायाः विषये अपि सः नियमः। कः नियमः? जलबिन्दुः निपातेन क्रमशः पूर्यते घटः, तादृशमस्ति। So is it like similarly or in the same way? In the same way. धर्मस्य घटः अपि पूरयति, धनस्य घटः अपि पूरयति, क्रमशः। विद्या अपि लास्ट ईयर I mean like in प्रवेश क्षणशः कणशश्चैव विद्याम् अर्थं च साधयेत्। आमां सत्यं, तथैव कणश्च क्षणश्च विद्या अर्थं च साधयेत्। कणस्त्यागो कुतो विद्या, कणस्त्यागो कुतो क्षणस्त्यागो कुतो विद्या, कणस्त्यागो कुतो धनम्। सुभाषितमस्ति। तर्हि अग्रे गच्छामः। स्पष्टमस्ति वा सर्वेषां कृते? सुकन्या महोदय? आं महोदय। अनिल महोदय स्पष्टमस्ति वा? आं महोदय। उत्तमम्, अस्तु। जलबिन्दु निपातेन। अग्रे कार्तिक महोदय भवान् स्वीकरोतु अग्रिमं सुभाषितं। स्वभावं न जः, भवान् एव स्वीकृतवान् खलु अधुना? अग्रे कस्य क्रमः अस्ति? क्षम्यतां, कार्तिक महोदय अनन्तरं लक्ष्मी महोदय भवती स्वीकरोतु। करोतु। स्वभावं न जहात्येव साधुरापद्गतोऽपि सन्। स्वभावं न जहात्येव साधुरापद्गतोऽपि सन्। गतः अपि। आपद्गतः अपि सन्। कपूरः पावकस्पृष्टः सौरभं लभते तराम्। अधुना प्रथमं वाक्यं स्वीकरोतु। अधुना अत्र क्रियापदं किम् अस्ति लक्ष्मी महोदय? जहाति इति क्रियापदम् अस्ति। जहाति। कः जहाति? स्वभावं न जहाति। न कः? कर्ता कः अस्ति? सुभाषितकारः। साधुः न जहाति। अत्र किमस्ति? न जहाति। जहाति इत्युक्ते किं? त्यजति। न जहाति, न त्यजति। साधुः न त्यजति। साधुः किं न त्यजति? स्वभावं न त्यजति। स्वभावं न त्यजति।
साधुः स्वभावं न जहाति। कदा न जहाति? आपत् समये आपत्ति आगच्छति तदापि आपदगत सन्, आपदगत सन्, आपद इत्युक्ते विपरीत कालः, किंचित काठिन्यं यदा ते अनुभवन्ति तदापि ते स्वभावं न जहन्ति वा साधुः न स्वभावं न जहाति। कदा? आपदगत सन्। आपदगत इत्युक्ते आपदकालः गतः, नाम कस्मिन्नेव तत्र आपदः इत्युक्ते कष्टकालः। आपद इत्युक्ते एडवर्सिटी इति उच्यते खलु आङ्ग्लभाषायाम्। आपदगत सन्, सन् इत्युक्ते अगेन दैट इज शत्रुशानच् प्रत्यय सन्। तर्हि आपदगत सन्। ड्यूरिंग वा महोदय? ड्यूरिंग तादृशं वा? सन्? सन्, ड्यूरिंग मतलब यस यू कैन। तत्र शत्रु प्रत्यय अस्ति सन्। आपद गतः अपि सन्। अस् धातु वा? अस् धातु, अस् धातु अस्ति, तस्य शत्रु प्रत्यय अस्ति। तर्हि साधुः आपदगतः सन् अपि स्वभावं न जहाति इति वक्तुं शक्यते। अतः अधुना अहं पुनः एकवारं वाक्यं लिखामि। साधुः आपदगतः, क्षम्यताम्, आपदगतः सन् स्वभावं न जहाति एव जहाति। लक्ष्मी महोदय। कपूरः अत्र लभते पुनः क्रियापदम्। एकनिमिषं। कर्पूरः पावकस्पृष्टः सौरभं लभते तराम्। अत्र पावकः इत्युक्ते किम्? अग्निः। पावकः इत्युक्ते अग्निः। कर्पूरः इत्युक्ते अस्माकं कैम्फर् इति उच्यते खलु। कर्पूरः पावकस्पृष्टः, स्पृष्टः इत्युक्ते तस्य स्पर्शं भवति खलु। केन सह स्पर्शं भवति? कर्पूरस्य अग्नेः सह, क्षम्यताम्, कविना अग्निना सह कर्पूरस्य स्पर्शं भवति चेत् किं भवति? सुगन्धः। सुगन्धः आयाति। सौरभं लभते तराम्। तर्हि अत्र लिखामः। कर्पूरः अग्निना सह स्पर्शं करोति, स्पर्शं करोति चेदपि सौरभं, सुगंधं किं लभते तराम। लभते तराम तस्य अर्थः किम् अस्ति अत्र? तराम इत्युक्ते लभते, प्राप्नोति। लभते, सुगंधं लभते, लभते इति स्वीकुर्मः। लभते तराम इत्युक्ते तराम, तरतम प्रत्यय अस्ति लम। मोर, यू कैन से मोर। लभते तराम, अधिकं किंचित अधिकं तत्र सुगंधं लभते, लभते तराम। अधुना किमस्ति अर्थः?
सज्जना साधुजनाः यदा कपूरः यदि अग्नौ स्पर्शं भवति तदापि सुगन्धम् एव ददाति। अत्र अग्निस्पर्शम् इत्युक्ते कष्टम्, अतः तादृशमेव साधुजनाः अपि आपत् समये तस्य स्वभावं न त्यजति। परञ्च तत्र सम्बन्धः कः अस्ति अत्र पङ्क्तद्वयोः मध्ये? कपूरः अग्निस्पर्शं करोति, तत्र आपदि इति स्वीकुर्मः। आपदः अस्ति, परञ्च यद्यपि आपदः अस्ति तथापि तत्र सुगन्धं ददाति। तद्वत् साधुः किं करोति? यदा आपद्गते सति किं करोति? स्वभावं न त्यजति। नाम तस्य स्वभावः सुखदकारम् अस्ति खलु, आह्लादकारम् अस्ति खलु, सः न त्यजाति। तेन तथैव यथा अत्र सुगन्धः अस्ति तथा अत्र चिन्तयतु, सुगन्धः साधु ददाति। केन कारणेन ददाति? तेन तस्य स्वभावेन ददाति, स्वभावं न त्यजति। साधुजनाः सत्कार्यं, तादृश सत्कार्यं, परोपकारं, तादृशकार्यं कर्तुं न त्यजति, स्वभावं न त्यजति, स्वस्वभावं न त्यजति। कदा न त्यजति? आपत्काले न त्यजति इति तस्य अर्थः। स्पष्टमस्ति वा सर्वेषां कृते? महोदय, तराम् इत्युक्ते किम्? तराम् इति तरप्रत्ययः अस्ति तत्र। तराम् इत्युक्ते आङ्ग्लभाषायां कम्पेरेटिव् इति वदामः खलु। आम्, सुपर्लेटिव् कम्पेरेटिव् तथा अस्ति। आम् महोदय, तत्र सन् स्वभावं, रैट्? सन् स्वभावं, स्वस्वभावं, स्वस्य स्वभावं। नो, साधुः सन् स्वभावं, साधुः आपद्गतः अपि सन् स्वभावं न आपद्गतः सन् अत्र लिखितमस्ति खलु। साधुः आपद्गतः सन् स्वभावं न जहाति एव, अपि स्वभावं न त्यजति इति भवति। साधुः आपद्गतः सन् अपि स्वभावं न जहाति एव। सरस्वती महोदय? Yeah, that's what. आपद्गतः अपि सन् स्वभावं न त्यजति एव। आपद्गति अत्र लिखितमस्ति, परञ्च यदा तत्र पृथक् कुर्मः चेत् किं भवति? आपद्गतः सन् अपि, so in spite of getting into adversity, स्वभावं न त्यजति। So sun इत्युक्ते having gone, so he's going right now, so sun इत्युक्ते तत्र प्रत्ययः अस्ति sun। अग्रे कस्य क्रमः अस्ति? लक्ष्मी महोदय कृता। मम क्रमः अस्ति महोदय। गीता महोदय भवती स्वीकरोतु। गुणेषु क्रियतां यत्नः, गुणेषु क्रियतां यत्नः किमाटोपैः प्रयोजनं विक्रियन्ते न घण्टाभिर्गावः क्षीरविवर्जिताः। महोदय, पूर्वं कृतवन्तः वा? आमां कृतवन्तः। अहं किञ्चित् प्रतीक्षमानो अस्मि, नाम भवन्तः स्मरन्ति वा न वा इति अहं तत्र किञ्चित् परीक्षां कर्तुम् इच्छामि। पूर्वं कृतवन्तः, वयं कृतवन्तः। तर्हि पुनश्च एकवारं कुर्मः। क्षम्यताम्, किञ्चित् सुलभं भवति। करोतु गीता महोदय, करोतु। गुणेषु क्रियतां यत्नः। गीता महोदय? आं महोदय। अत्र गुणसम्पादनं कर्तुं
यत्नं करोतु आटोपैः किमपि प्रयोजनं नास्ति। यथा क्षीरविवर्जिताः गावः न विक्रीयन्ते even though घंटाभिः ते सन्ति तथापि न विक्रीयन्ते। यदि गावः न क्षीरं ददति चेत् ते न विक्रीयन्ते। अधुना प्रथमे वाक्ये किमस्ति लिखितं? गुणेषु क्रियतां यत्नः। कस्मिन् प्रयोगे अस्ति? तत्र क्रियापदं किं, कर्तापदं किम्? यत्नं यत्नः कर्मपदं, क्रियतां कर्मपदं। I mean, like kartrupadam is understood. गुणेषु यत्नः क्रियताम्। कर्मणि प्रयोगे अस्ति वाक्यं। गुणेषु यत्नः कर्मणि लोट् लकार अस्ति। गुणेषु यत्नः क्रियताम्। अत्र कर्मपदं किमस्ति? भवता इति स्वीकरोतु। भवद्भिः अथवा भवता। भवद्भिः गुणेषु यत्नः क्रियताम्। भवद्भिः गुणेषु यत्नः क्रियताम् नाम गुणसम्पादनार्थं यत्नः क्रियताम्। गुणसम्पादनार्थं यत्नः क्रियताम्। भवद्भिः गुणसम्पादनार्थं यत्नः क्रियताम्। किम् आटोपैः प्रयोजनम्? आटोपः इत्युक्ते यानि कार्याणि सन्ति यत्र वस्तुतः किमपि लाभः नास्ति। आटोपैः शृङ्गारः इति उच्यते खलु। शृङ्गारः वा बाह्यप्रदर्शनं केवलं। किम् आटोपैः प्रयोजनं? प्रयोजनम् इत्युक्ते किम्? उपयोगं। किम् आटोपैः उपयोगम्? अग्रे तस्य उदाहरणं ददति। तत्र विक्रियन्ते न। करोतु गीता महोदय। न विक्रियन्ते घंटाभिर्गावः क्षीरविवर्जिताः I mean, like क्षीरविवर्जिताः तत्र गावः नास्ति महोदय। क्षीरविवर्जिताः गावः न विक्रियन्ते even though घंटाभिः ते सन्ति। अत्र पृथक् कुर्मः। विक्रियन्ते न घंटाभिः गावः न विक्रियन्ते विसर्ग विषयते महोदय। कीदृश गावः? क्षीरविवर्जितगावः। विवर्जित
ताः गावः, क्षीरविवर्जिताः गावः न विक्रियन्ते। न विक्रियन्ते। क्षीरविवर्जिताः गावः न विक्रियन्ते घंटाभिः। क्षीरविवर्जिताः, क्षीरविवर्जिताः इत्युक्ते किम्? क्षीरं न ददाति, दुग्धं न ददाति, दुग्धं न ददाति। तर्हि गावः दुग्धं न ददति, गावः दुग्धं न ददति। क्षीरविवर्जिताः गावः, क्षीरविवर्जिताः गावः न विक्रियन्ते, न विक्रियन्ते। यद्यपि घंटाभिः, यद्यपि घंटाभिः तथापि न विक्रियन्ते। करोतु, विवरणं करोतु गीता महोदय। महोदय संस्कृतेन करोतु, प्रयत्नं करोतु। तदेव अभ्यासः अस्ति खलु। करोतु, प्रयत्नं करोतु। याः गावः क्षीरं न ददति, ताः गावः घंटाभिः यद्यपि घंटाभिः तथापि न विक्रियन्ते। नाम कोऽपि यदा गोः तत्र कंठे यदा घंटा अस्ति परञ्च सा क्षीरविवर्जिता अस्ति, तर्हि तस्य विक्रयणं भवति वा? न भवति। यदा सा दुग्धं न ददाति तर्हि तस्य विक्रयणं न भवति। यद्यपि तत्र घंटा अस्ति, शृङ्गे केचन नाम तत्र किं वदामः, तत्र वर्णलेपिताः शृङ्गाः सन्ति, तथापि तस्य विक्रयणं नाम तस्याः विक्रयणं न भवति खलु, न भवति। अतः सुभाषितकारः किं वदति गीता महोदय? अतः गुणेषु गुणसम्पादनार्थं यत्नं करोतु, न तु आटोपैः प्रयोजनं नास्ति। गोः गुणं किम् अस्ति? दुग्ध, नाम तस्य दुग्धदन वा किं, दुग्धम् इति तस्य गुणः, तस्याः गुणः अस्ति खलु। यदा गुणः नास्ति, यदा तस्यां गुणः नास्ति, दुग्धददानं दुग्धस्य गुणं नास्ति, तर्हि तत्र तस्य नाम मूल्यं किमपि नास्ति खलु। तस्याः मूल्यम् अस्ति वा? नास्ति। गोः मूल्यम् अस्ति वा? नास्ति। अत्र गावः इत्युक्ते धेनुः। तत्र शब्दः किमस्ति? गौ इति शब्दः अस्ति प्रातिपदिकं। गोः, गावौ, गावः, गां, गावौ, गाः, गवा, गोभ्यां, गोभ्यः, गोभिः, गवे, गोभ्यां, गोभ्यः, गोभ्यः, गोः, गोभ्यां, गोभ्यः, गोः, गोभ्यां, गोभ्यः, गोः,
गवोः गवाम् गवोः गवाम् गवाम् गवी गवोः गोषु गवी गवोः गोषु गोषु हे संबोधनम हे किमस्ति अत्र हे गावौ हे गावः हे गावः हे गौ हे गौः हे गौ हे गावौ हे गावः अत्र स्त्रीलिंगे अपि समानम् अस्ति स्त्रीलिंगे पुल्लिंगे अपि समानम् अस्ति यदा धेनु इति वदामः धेनु इति वदामः चेत् स्त्रीलिंगे अस्ति खलु परञ्च अत्र गौ इति शब्दः स्त्रीलिंगे पुल्लिंगे द्वयोः मध्ये अस्ति so it means a female cow it means a cow and a bull both cow gau go ho इति अस्ति हे गौः तत्र विसर्गः अस्ति हे गौः एतदस्ति वा एतादृशम् अस्तु गवा गोभ्यां गोभिः गौः किञ्चित् असाधारण शब्दम् अस्ति अतः एतत् स्वीकुर्मः कस्य क्रमः अस्ति अग्रे मम वारः महोदय करोतु महोदय पापान् निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः मित्रस्य लक्षणम् अस्ति कानि लक्षणानि सन्ति अत्र मित्राणि किं कुर्वन्ति पापात् निवारयति पापात् निवारयति योजयते हिताय योजयते गुह्यं निगूहति निगूहति गुह्यम् इत्युक्ते दुर्गुणः वा गुह्यम् इत्युक्ते सीक्रेट् नाम सीक्रेट् गुप्तम् अस्तु निगूहति न वदति किमपि न वदति गुणान् प्रकटीकरोति आपद्गतं च न जहाति आपद्गतं च न त्यजति ददाति काले काले ददाति इत्युक्ते समयः ददाति आपद्गतं न त्यजति अनन्तरं आपद्गते नाम तस्मिन् काले समयः अपि ददाति स्वसमयम् अपि ददाति सन्मित्रं लक्षणम् इदं प्रवदन्ति सन्तः वदन्ति एतदेव सन्तः प्रवदन्ति एतः एव एतानि लक्षणानि एतानि लक्षणानि पापात् निवारयति नाम पापात् तत्र पापात् रक्षति पापात् त्रायति पापात् निवारयति नाम पापात् यदा अधर्मे मार्गे वयं गच्छामः वा कोऽपि गच्छति चेत् पापात् निवारयति मित्रं पापात् निवारयति यत्किमपि हिताय अस्ति यत्किमपि अस्माकं कृते हिताय अस्ति तत्र योजयते तत्र मित्रं योजयते गुह्यं निगूहति इत्युक्ते न वदति गुह्यं सीक्रेट्स् यत्किमपि नाम दुर्गुणाः यत्किमपि अस्ति गुह्यं न वदति निगूहति गुप्त गुणान् प्रकटीकरोति नाम यदा केचन सम्यक् गुणाः सन्ति उत्तमाः गुणाः सन्ति चेत् तेषां प्रकटनं करोति नाम तेषां किञ्चित् विवरणं करोति तत्र मम मित्रः उत्तमः अस्ति उत्तमः वदति तादृशम् आपद्गतं च न जहाति ददाति काले किञ्चित् समयः ददाति आपद्गतं
अनन्तरं सन्मित्रम् अस्तु। स्पष्टमस्ति वा? सरलमेव अस्ति खलु? आम् महोदय। अवगतं वा अखिला महोदय? कानि लक्षणानि सन्ति मित्राणि? सन्मित्रः कथं भवितव्यम् इति सुभाषितकारः वदति। Can you please show the सन्मित्रः आपत्काले न त्यजति। आपत्काले न त्यजति। अग्रे पापान् निवारयति। पापात् निवारयति। पापात्। मित्रः यथा पापकार्यं कर्तुं चिन्तयति तदा न करोतु इति वदति। हितविषये प्रचोदयति। तस्य दुर्गुणं तस्य समीपे एव आगत्य वदति। तस्य उत्तमविषयं सर्वेषां मध्ये प्रकटनं करोति। उत्तमम्। आपत्समये तं न त्यजति। तस्य समीपे एव भूत्वा तस्य सहायं करोति। यदा द्रव्यविषयं वा अन्य विषयाणाम् उपयोगम् आवश्यकं चेत् सः प्रथमतया करोति। एतत् सन्मित्रस्य लक्षणम् इति सन्तः वदन्ति। उत्तमम्। एतदपि स्वीकुर्मः। किञ्चित् कालः अवशिष्टः अस्ति, 5 निमेषाः। कस्य क्रमः अस्ति अधुना? मम क्रमः। भवत्याः करोतु। विपदि धैर्यं। विपति धैर्यं मदाभ्युदये क्षमा। तदसि वाक्पटुता युधि विक्रमः। यशसि चाभिर्रुचिर्व्यसनं श्रुतौ। प्रकृति सिद्धमिदं हि महात्मनाम्। अत्र विपदी एक शब्द अस्ति। धैर्यं। अभ्युदये। अत अभ्युदये। अतः धैर्यम् अथ अभ्युदये। अभ्युदये क्षमा। विपदी धैर्यं। विपदी इत्युक्ते विपत् काले, नाम आपत्काले। विपदी धैर्यम्। अभ्युदये क्षमा। अभ्युदये इत्युक्ते in case of any mistake to them. अभ्युदय इत्युक्ते सम्यक् काले इति चिन्तयतु। सम्यक् काले। समृद्धिः। समृद्धिः अपि वक्तुं शक्नुमः। कथमस्ति समृद्धिः? समृद्धेः काले। अभ्युदये सम्यक् काले। समृद्धेः काले क्षमा। सदसि वाक्पटुता। सदसि सदसि सभायां वाक्पटुता। अग्रे युद्धे विक्रमः। युद्धे विक्रमं प्रदर्शयति। युद्धे विक्रमः। यशसि च अभिरुचि। यशसि च अभिरुचि। अभिरुचि इत्युक्ते किम्? डिसइंटरेस्ट। अभिरुचि इत्युक्ते आसक्तिः, इच्छा। यशसि अभिरुचिः। Oh, does that mean like he's interested in fame? यशसि to be successful. यशसि। अत्र यशसि सप्तमी सप्तमी एकवचने रूपम् अस्ति। एकवचनस्य रूपम् अस्ति। यशसि। यश यशांसि। यश यशसि यशांसि तथा अस्ति।
यशसि यशसि अभिरुचि अनन्तरं व्यसनं श्रुतौ व्यसनं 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 श्रुतौ व्यसनं व्यसनं व्यसनम् इत्युक्ते किम्? कष्टं न न पुनः आसक्तिः इति चिन्तयामि। इच्छा आसक्तिः तादृशं व्यसनं వ్యసనం is like a habit, right? Habit, no? Habit. अत्र किम् अस्ति? महात्मानां महात्मनां प्रकृतिः स्वभावं महात्मानां स्वभावं व्यसनं श्रुतौ अस्ति महोदय। व्यसनं श्रुतौ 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 व्यसनम् अस्ति। श्रुतौ व्यसनं महात्मानां योग्यमस्ति वा? महात्मानां श्रुतौ व्यसनं महात्मानां श्रुतौ। आं महोदय। महात्मानां विपदि धैर्यम् अत अभ्युदये क्षमा सदसि वाक्पटुता युद्धि विक्रमः यशसि अभिरुचिः श्रुतौ व्यसनम्। इदं प्रकृति सिद्धं हि इदं प्रकृति सिद्धं हि तादृशं। महात्मानां व्यसनं महात्मानां इच्छा महात्मानां इच्छा महात्मानां इच्छा कथं? श्रुतौ श्रुतौ क्षम्यताम् श्रुतौ प्रकृति सिद्धम इत्युक्ते तथैव अस्ति। प्रकृति सिद्धम इदम प्रकृति सिद्धम। सो दिस इज बाय नेचर महात्मानां इज अचीवर्स और किं वदामः सज्जनाः। हाँ, ये सज्जनाः वा साधवः ये किमपि साधयन्ति अस्माकं तेषां जीवने ये किमपि साधयन्ति महात्मानां तेषां गुणाः कीदृशाः सन्ति? विपदि धैर्यं दर्शयति। महात्मानः विपदि धैर्यं दर्शयन्ति, अभ्युदये क्षमा दर्शयन्ति, सदसि वाक्पटुता दर्शयन्ति, युधि विक्रमः दर्शयन्ति, यशसि अभिरुचि दर्शयन्ति इति तेषां गुणाः सन्ति। स्पष्टमस्ति वा? अत्र यदा वयं लिखामः व्यसनं श्रुतौ कीदृश अधुना अत्र अहं पुनः न लिखामि। विपदि धैर्यम् अभ्युदये क्षमा सभायां अभ्युदय इत्युक्ते सम्यक् कालः अस्ति, तस्मिन् समये बहु धनम् अस्ति वा पदम् अस्ति। यदा कर्मकरः किमपि अनुचित कार्यं करोति तत्र क्षमा दर्शनीया न तु ताडनं। क्षमा यद्यपि ताडनं कर्तुं शक्नोति तथापि सः क्षमां दर्शयति इति तस्य अर्थः अस्ति। अनन्तरं यशसि अभिरुचिः यशसि तत्तु जातः। अनन्तरं युधि विक्रमः एतादृशानाम् अस्ति। एकम् अन्तिमं स्वीकुर्मः। राजश्री महोदय भवती स्वीकरोतु, भवत्याः क्रमः अन्तिमे अस्ति अतः। आं महोदय। करोतु। रत्नैर्महाब्धे स्तुतुर्शन देवान भेजिरे भीम विषणे भीतं सुधां विना न प्रययुर्विरामं न निश्चितार्था विरमन्ति धीराः
धीराः न विरमन्ति। प्रथमं पंक्तिं स्वीकरोतु। रत्नैः महाब्धे महाब्धे तु महाब्धे न अनन्तरं स्वीकुर्मः। महाब्धे रत्नैः न तुतुषु इत्युक्ते तुतुषु इत्युक्ते सन्तुष्टं, न सन्तुष्टं, न तुतुषु। महाब्धे न तुतुषु रत्नैः महाब्धे रत्नैः न तुतुषु देवाः न भोजिरे भेजिरे अस्ति वा? हाँ, भेजिरे भीमविषीण भीतिम्। देवाः भेजिरे इत्युक्ते किम्? हाँ, एकनिमिष। सर्वेषां समीपे समयः अस्ति वा? अधुना समयः जातः, तर्हि किञ्चित् नाम 5 निमिषाः सन्ति वा सर्वेषां समीपे? किञ्चित् अधिकं स्वीकुर्मः। आं महोदय। अत्र स्वीकुर्मः। हाँ हाँ, राजश्री महोदय, प्रथमं रत्नैः महाब्धे रत्नैः महाब्धे अधुना अत्र क्रमः सम्यक् कुर्मः। महाब्धे रत्नैः न तुतुषुः न तुतुषुः अत्र क्षम्यताम्, अत्र पुनः प्रथमं देवाः महाब्धे रत्नैः न तुतुषुः इति अस्ति। भीमविषेण भीमविषेण इत्युक्ते विषमस्ति खलु? आं महोदय। भीम इत्युक्ते अधिकं विषेण भीमविषेण न भीतिं भीतिं न भेजेरे इति अस्ति। क्षम्यतां, भीतिं न भेजिरे। भेजिरे इत्युक्ते किं? भवति इति स्वीकरोतु। भीतिं न भेजे, न अनुभवति। अग्रे सुधां विना न सुधा इत्युक्ते अमृतम् विना न विरामं न प्रयुयुः क्षम्यतां। सुधां विना न प्रयुयुः न तिष्ठेयुः न तिष्ठेयुः। के न तिष्ठेयुः? देवाः सुधां विना न तिष्ठेयुः। विरामं न प्रयेयुः, न विरामं न तिष्ठे न स्वीकुर्युः, तिष्ठे न प्रयेयुः। धीराः न निश्चितार्थं धीराः न वीरमन्ति धीराः कदा पर्यन्तं न वीरमन्ति? निश्चितार्थात् निश्चित
निश्चित अर्थात न विरमन्ति, नाम लक्ष्य साधनात् पर्यन्तं ते कार्यं कुर्वन्ति। राजश्री महोदय। हाँ, अत्र किं वदति सुभाषितकारः? देवाः महाब्दे, महाब्दे इत्युक्ते समुद्रे, देवाः समुद्रे रत्नैः न तुतुषुः, नाम ते समाधानं न प्राप्नोति, रत्नेन सन्तुष्टं न भवति, भीम अधिकं विषेण अपि सः ते भीताः न भवन्ति, ते तत्रैव तिष्ठन्तः कार्यं कुर्वन्ति। तथा धीराः निश्चित अर्थात् पर्यन्तं, नाम लक्ष्य प्राप्ति पर्यन्तं कार्यं न त्यजन्ति, धीराः न विरमन्ति, न तिष्ठन्ति। तद्वत् वीराः न धीराः न तिष्ठन्ति इति अर्थः अस्ति। अवगच्छति वा कार्तिक महोदय? इंदिरा महोदय? जया महोदय भवती न स्वीकृतवती, अग्रिमवारं ततः एव आरम्भं करिष्यामः। स्वप्ना महोदय अवगच्छति वा? न अवगच्छति। I have to think about it. Oh, you have to think. So like the gods were not happy just by getting the Amrut, and they did not, in spite of all the adversities, they did not stop. And so in the same way, Dhiraha, the achievers, don't stop by achieving small gains. They keep on going and until they achieve their goal. Iti tasya tatparyam asti. अस्तु, समापयामः। इंदिरा महोदय, कोऽपि प्रश्नः अस्ति वा चेत् पृच्छतु। नास्ति। गृहकार्याणि प्रश्नपत्राणि अखिला महोदय एव प्रेषयन्ति वा जनाः? If they can send it to Indra Mahodaya and Sukanya Mahodaya, can they just send it to Akhila Mahodaya? She can upload it on this one. Yeah. Tatra, she will make them the admin or whatever, so they can access all that. Yeah. Either that way or she will put it herself. Either. अस्तु तर्हि वदतु। अग्रिमे सप्ताहे पुनः एकवारं गौणकर्मा that you please clarify. आमामां, तस्य चर्चां कुर्मः, चिन्ता नास्ति। अस्तु, शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। हरि ओम। गुरुभ्यो नमः। हरि ओम। अस्तु, पुनर्मिलामः अग्रिमे सप्ताहे। तावत्पर्यन्तं सर्वे सुष्ठुः भवन्तु, अभ्यासं कुर्वन्तु, कर्मणि कर्तरि प्रयोगस्य अभ्यासं कुर्वन्तु। पुस्तकमस्ति चेत् पुस्तकं स्वीकृत्य अभ्यासं कुर्वन्तु सर्वे, कृपया। मिलामः। धन्यवादः। धन्यवादः। धन्यवादः महोदय। धन्यवादः।